श्री लक्ष्मी नारायणाष्टकम् आर्तानं दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणां भोधिम् आपद्भान्धवमच्युतम् अशेषदुःखसान्त्यर्धं लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्तिगम्यं सर्वगुणाकरम् अशेषदुःखसान्त्यर्धं लक्ष्मीनारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्धं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्धं लक्ष्मीनारायणं भजी पीताम्भरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखसान्त्यर्धं लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेष दुःखसान्त्यर्धं लक्ष्मीनारायणं भजे यपटित्प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तत् विष्णुलोकं स गच्छति इति श्रीलक्ष्मीनारायणाष्टकम्